प्रथमः सर्गः हनुमत समुद्रतरणम्। श्रीरामचन्द्राय नमः। ततो रावणनीताया सीताया शत्रुकर्षणः ईश पद्मन्वेष्टुं चारणाचरिते पथि दुष्करं निष्प्रतिद्वन्द्वं चिकीर्षन् कर्मवानरः समुदग्रशिरो ग्रीवो गवां पतिरिवाबभौ अथ वैडूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचारयतासुकम् द्विजान् वित्रासयन् धीमान्नुरसा पादपान् हरन् मृगांश्च सुबहून् निघ्नन् प्रवृद्ध इव केसरी नीललोहितमाञ्जिष्ट पद्मवर्णैसितासितैः स्वभावविहितैश्चित्रैर्धातुभिः समलङ्कृतम् उत्पपातात वेगेन वेगवान् विचारयन् स मत्तको यष्टिभकान् पादपान् पुष्पशालिनः उद्वहन्नूरुवेगेन जगाम विमलेऽम्बरे कामरूपिभिराविष्टम् अभीक्ष्णं सपरिच्छदैः यक्ष किन्नर गन्धर्वैर्देवकल्पैश्च पन्नगैः सेव्यमाने गिरिश्रेष्ठे बहुनागवरायुते तिष्ठन् कपिवरस्तत्र हृदे नाग इवाबभौ स सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकार गमने मतिम् अञ्जलिं प्राङ्मुखः कुर्वन् पवनायात्मयोनये ततो हि वव्रदे गन्तुं दक्षिणो दक्षिणां दिशं प्लवङ्गप्रवरैर्दृष्ट प्लवने कृतनिश्चयः वव्रदे रामवृद्ध्यर्थं समुद्र इव पर्वसु निष्प्रमाणशरीरः लिङ्घ्य ईश्वरर्णवम् बाहुभ्यां पीडयामास चरणाभ्यां च पर्वतं स च चालाचलश्चापि मुहूर्तं कपिपीडितः तरूणां पुष्पिताग्राणां सर्वं पुष्पमशातयत् तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलो बभौ पुष्पमयो यथा पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः सलिलं सम्प्रसुस्राव मदमत्त इव द्विपः तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः प्रीतिर्निवर्तयामास काञ्चनाञ्जनराजती मुमोच च शिला शैलो विशाला सुमनः शिला मध्यमेनाचिषा जुष्टो भूमराजिरिवानलः हरिणा पीड्यमानानि सर्वतः गुहाविष्टानि भूतानि विनेदुर्विकृतैस्वरैः समहासत्त्वसंनादः शैलपीडानितजः पृथिवीं पूरयामास दिशश्चोपवनानि च शिरोभिः सर्पा व्यक्तस्वस्तिकलक्षणैः अमन्तः पावकं घोरं ददंशु दर्शनैः शिलाः सहस्रदाशविषैर्दष्टा कुपितैस्तैर्महाशिलाः जज्वलुः पावकोद्दीप्ता विविदुश्च सहस्रदा यानि चौषधजालानि तस्मिन् जातानि पर्वते विषज्ञान्यपि नागानां न शेकुः शमितुं विषम् विद्यतेऽयं गिरिर्भूतैरिति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मात् उत्पेतुः स्त्रीगणैः सह पानभूमिगतं हित्वा हैममासवभाजनं पात्राणि च महार्हाणि करकांशहिरण्मयान् लेह्यानुच्चावचान् भक्ष्यान् मांसानि विविधानि च
आशभानि च चर्माणि खड्गांश्च कनकत्सरून् कृतकण्ठगुणाक्षीबा रक्तमाल्यानुलेपनाः रक्ताक्षा पुष्कराक्षाश्च गगनं प्रतिपेदिरे हारनूपुरकेयूर पारिहार्यधरा स्त्रियः विस्मिता सस्मितास्तस्तुर्आकाशे रमणैः सह दर्शयन्तो महाविद्यां विद्याधरमहर्षयः सहितास्तत्तुराकाशे वीक्षां चक्रुश्च पर्वतं शुश्रुवुश्च तदा शब्दं ऋषीणां भावितात्मनां चारणानां च सिद्धानां स्थितानां विमलेम्बरे एष पर्वतसङ्काशो हनुमान् मारुतात्मजः तितीर्षति महावेग सागरं मकरालयम् रामार्तं वानरार्तं च चिकीर्षन् कर्म दुष्करं समुद्रस्य परं पारं दुष्प्रापं प्राप्तुमिच्छति इति विद्याधरा श्रुत्वा अचस्तेषां तपस्विनां तमप्रमेयं ददृशुः पर्वते वानरर्षभं दुदुवे च स रोमाणि चकम्पे चाचलोपमः ननाद सुमहानादं सुमहानिवतो यदः आनुपूर्व्येण वृत्तं च लाङ्गूलं लोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगं तस्य लाङ्गूलमाविद्धम् अतिवेगस्य पृष्ठतः ददृशे गरुडेनेव क्रियमाणो महोरगः बाहु संस्तम्भयामास महापरिगसन्निभौ ससाद च कपिकट्यां चरणौ संचुकोच च संहृत्य च भुजौ श्रीमान् तथैव च शिरोधरां तेजः सत्त्वं तथा वीर्यम् आविवेश स वीर्यवान् मार्गमालोकयन् दूराद् ऊर्ध्वं प्रणिहिते क्षणः रुरोध हृदये प्राणान् आकाशमवलोकयन् पद्भ्यां दृढमवस्थानं कृत्वा स कपिकुञ्जरः निकुञ्च्य कर्णौ हनुमान् उत्पतिष्यन् महाबलः वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् यथा राघवनिर्मुक्तः शरश्वसनविक्रमः गच्छेत्तद्वद्गमिष्यामि लङ्कां रावणपालितां न हि द्रक्ष्यामि यदि तां लङ्कायां जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीतां न द्रक्ष्याम्यकृतश्रमः बद्ध्वा राक्षसराजानाम् आनयिष्यामि रावणं सर्वथा कृतकार्योऽहम् एष्यामि सह सीतया आनयिष्यामि वा लङ्कां समुत्पाट्य स रावणाम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः उत्पपातात् वेगेन वेगवान् विचारयन् सुपर्णम् इव चात्मानं मेने स कविकुञ्जरः समुत्पतति तस्मिंस्तु वेगात् ते नगरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः स मत्तको यष्टिभकान् पादपान् पुष्पशालिनः उद्वहनूरुवेगेन जगाम विमलेम्बरे ऊरुवेगोद्धता वृक्षा मुहूर्तं कपिमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तदूरुवेगोन्मथिताः शालाश्चान्येन गोत्तमाः अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिं सुपुष्पिताग्रे बहुभिः पादपैरन्वितः कपिः हनुमान् पर्वतोकारो बभूवाद्भुतदर्शनः सारवन्तोत ये वृक्षा न्यमज्जल्लवनाम्भसि भयादिव महेन्द्रस्य पर्वतावरुणालये स नानाकुसुमैकीर्णः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः कद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवाशीर्यन्त सलिले निवृत्ताः सुहृदो यताम् लघुत्वेनोपपन्नं तद् विचित्रं सागरे अपतत्
द्रुमाणां विविधं पुष्पं कपिवायुसमीरितम् ताराचितमिवाकाशं प्रबभौ स महार्णवः पुष्पौघेनानुबद्धेन नानावर्णेन वानरः बभौ मेघ इवोद्यन्वै विद्युद्गणविभूषितः तस्य वेगसमादूतैः पुष्पैस्तोयमदृश्यत तारभिरभिरामाभिरुदिताभिरिवाम्बरं प्रचकर्ष महामेघं समुपोद्घात विद्युतं समुत्पतितमेघस्य समुद्भूतजलस्य च तस्याम्बरगतौ बाहु ददृशा ते प्रसारितौ पर्वताग्रोद्विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पिबन्निव पभौ चापि चोर्मिमालं महार्णवं पिपासुरिव चाकाशं ददृशे स महाकपिः तस्या विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने विप्रकाशे ते पर्वतस्था विवानलौ पिङ्गे पिङ्गाक्षमुख्यस्य बृहति परिमण्डले चक्षुषी सम्प्रकाशेते चन्द्रसूर्या विवोदितौ मुखं नासिकया तस्य ताम्रया ताम्रमाबभौ सन्ध्यया समभिस्पृष्टं यथा सूर्यस्य मण्डलं लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लाङ्गूलचक्रेण महान् शुक्लदंश्रो नीलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः दिग्देशानाभिताम्रेण रराज स महाकपिः महतादारितेनेव गिरिर्गैरेकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तरगतो वायुर्जीमूत इव गर्जति खे यदा निपतन्त्युल्का ह्युत्तरान्ताद्विनिसृता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः पतत्पतङ्गसङ्काशो जायतः शुशुभे कपिः प्रवृद्ध इव मातङ्ग कक्षया बध्यमानया उपरिष्टाच्चरीरेण छायया चावगाढया सागरे मारुताविष्टा नौरिवासीत् तदा कविः यं यं देशं समुद्रस्य जगामस महाकविः स तस्याङ्गवेगेन सोन्माद इव लक्ष्यते सागरस्योर्मिजालानि पुरसा शैलवश्मना अभिघ्नं स्तु महावेगः कुप्लुवे स महाकविः कपिवातश्च बलवान् मेघवातश्च निःसृतः सागरं भीमनिर्घोषं कम्पयामास तुदृशं विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्बसि कुप्लुवे कपिशार्दूलो विकिरन्निवरोदसि मेरुमन्दरसङ्काशान् उद्गतान् स महार्णवे अत्यक्रामन् महावेगस्तरङ्गान् गणयन्निव तस्य वेगसमुद्धूतं जलं स जलदं तथा अम्बरस्तं विव्राज शारदाभ्रम् इवाततं तिमिनक्रजशाकूर्म दृश्यन्ते विवृतास्तदा वस्त्रापकर्षणेनैव शरीराणि शरीरिणां प्लवमानं समीक्ष्यात भुजङ्गाः सागरालयाः व्योम्नीतं कपिशार्दूलं सुपर्ण इति मेनिरे 10 योजनविस्तीर्णा 30 योजनमायता छाया वानरसिंहस्य जले चारुतराभवत् श्वेताभ्रघनराजीव वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया वितता लवणाम्भसि शुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृतैवार्णवः आपाते पक्षिसङ्गानां पक्षिराज इव व्रजन् हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा पाण्डुरारुणवर्णानि नीलमाञ्जिष्टकानि च कपिना कृष्यमाणानि
महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते प्लवमानं सुतं दृष्ट्वा प्लवङ्गं त्वरितं तदा ववर्षुः पुष्पवर्षाणि देवगन्धर्वदानवाः ततापनहितं सूर्य प्लवन्तं वानरेश्वरं विषेवे च तदा वायु रामकार्यार्थसिद्धये ऋषयस्तुष्टुश्चैनं प्लवमानं विहाय सा जगुश्च देवगन्धर्वा प्रशंसतो महौजसं नागाश्च तुष्टुहुर्यक्षा रक्षांसि विबुधा खगाः प्रेक्ष्य सर्वे कपिवरं सहसा विगतक्लमम् तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति इक्ष्वाकुकुलमानाति चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः करिष्यामि भविष्यामि सर्ववाचो विवक्षताम् अहमिक्ष्वाकुनाथेन सागरेण विवर्धितः इक्ष्वाकुसचिवश्चायं नावसीदितुमर्हति तथा मया विधातव्यं विश्रमेत यथा कपिः शेषं च मयि विश्रान्ता सुखेनातिपतिष्यति इति कृत्वा मतिं साध्वीं समुद्रश्चन्नमम्भसि हिरण्यनाभं मैनाकम् उवाच गिरिसत्तमं त्वमिहासुरसङ्घानां पातालतलवासिनां देवराज्ञा गिरिश्रेष्ठ परिघः सन्निवेशितः त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यतां पातालस्याप्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगोदमदश्चैव शक्तिस्ते शैलवर्धितुं तस्मात् सञ्चोदयामि त्वाम् उत्तिष्ठ गिरिसप्तम स एष कपिशार्दूलस्त्वाम् उपर्येति वीर्यवान् हनुमान् रामकार्यार्थं भीमकर्मा कमाप्लुतः अस्य साह्यं मया कार्यम् इक्ष्वाकुकुलवर्तिनः मम हीक्ष्वाकवः पूज्याः परं पूज्यतमास्तव कुरु साचिव्यमस्माकं नः कार्यमतिक्रमेत् कर्तव्यमकृतं कार्यं तथामन्युमुदीरयेत् सलिलादूर्ध्वमुत्तिष्ठ तिष्ठत्वेश्य कपिस्त्वयि अस्माकम् अतिथिश्चैव पूज्यश्च प्लवतां वरः सामीकरमहानाभ देवगन्धर्वसेविता हनुमान् त्वयि विश्रान्तस्ततः शेषं गमिष्यति काकुत्स्थस्यानृशंस्यं च मैथिल्याश्च विवासनं श्रमं च प्लवगेन्द्रस्य समीक्षोत्तातुमर्हसि हिरण्यनाभो मैनाको निशम्य लवणाम्भसः उत्पपातजलात्तूर्णं महाद्रुमलतायुतः स सागरजलं भित्त्वा बभूवाभ्युत्थितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः स महात्मा मुहूर्तेन पर्वतस्थलिलावृतः दर्शयामास शृङ्गानि सागरेण नियोजितः शातकुम्भनिभैः शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैरालिखिद्भिरिवाम्बरं तप्तजाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशम् अभवत् काञ्चनप्रभं जातरूपमयैः शृङ्गैर्भ्राजमानैः स्वयं प्रभैः आदित्यशतसङ्काश सोऽभवत् गिरिसत्तमः समुत्थितमसङ्गेन हनुमानग्रतस्थितं मध्ये लवणतो यस्य विघ्नोऽयम् इति निश्चितः तमाकाशगतं वीरम् आकाशे समुपस्थितः प्रीतो हृष्टमनावाक्यम् अब्रवीत् पर्वतः कपिं मानुषं धारयन् रूपम् आत्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम निपत्य मम शृङ्गेषु विश्रामस्त्वयथा सुखं राघवस्य कुले जाते उदधिः परिवर्धितः स त्वां रामहिते युक्तं प्रत्यर्चयति सागरः
कृते च प्रतिकर्तव्यम् एष धर्मः सनातनः सोऽयं तत्प्रतिकारार्थी त्वत्तस्सम्मानमर्हति त्वन्निमित्तम् अनेनाहम् बहुमानात् प्रचोदितः योजनानां शतं चापि कपिरेष खमाप्लुतः तव सानुषु विश्रान्तः शेषं प्रक्रमतामिति दृष्टत्वं कपिशार्दूल मयि विश्रम्य गम्यताम् तदिदं गन्धवत् स्वादु कन्दमूलफलं बहु तदा स्वाद्य हरिश्रेष्ठ विश्रान्तो अनुगमिष्यसि अस्माकमपि सम्बन्धः कपिमुख्यत्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मज तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर अतिथि किल पूजारः प्राकृतोऽपि विजानता धर्मं जिज्ञासमानेन किं पुनस्त्वादृशो महान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर पूजिते त्वहि धर्मज्ञ पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् पूर्वं कृतयुगे तात पर्वताः पक्षिणो भवन् ते हि जग्मुदिशः सर्वा गरुडानिलवेगिनः ततस्तेषु प्रयातेषु देवसङ्घाः सहर्षिभिः भूतानि च भयं जग्मुस्तेषां पतनशङ्कया ततः क्रुद्धसहस्राक्ष पर्वतानां शतक्रतुः पक्षांश्छेदवज्रेण तत्र तत्र सहस्रशः स माम् उपगतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मनाम् अस्मिन् लवणतो ये च प्रक्षिप्तः प्लवगोत्तम गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्यो हि मम मारुतः त्वया मे ह्येष सम्बन्धः कपिमुख्यमहागुणः तस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनाः कर्तुं त्वमर्हसि महाकपे श्रमं मोक्षय पूजां च गृहाण कपि सप्तम प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिश्रेष्ठस्तं नवोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरेषोऽपनीयतां त्वरते कार्यकालो मे नश्चाप्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरे इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव स पर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिर् आशीर्विरनिलात्मजः अतोर्ध्वं दूरमुत्पत्य हित्वा शैलमहार्णवौ विदो पन्थानमास्ताय जगाम विमलेऽम्बरे ततश्चोर्ध्वगतिं प्राप्य गिरिं तम् अवलोकयन् वायुसूनु निरालम्बे जगाम विमलेऽम्बरे तद्वितीयं हनुमतो दृष्ट्वा कर्म सुदुष्करम् प्रशशंसुः सुराः सर्वे सिद्धाश्च परमर्षयः देवताश्चाभवन् तुष्टास्तत्रस्तास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः उवाच वचनं धीमान् परितोषा सगद्गदम् सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः हिरण्यनाभशैलेन्द्र परितुष्टोऽस्मि ते वृषम् अभयं ते प्रयच्छामि तिष्ठ सौम्य यथा सुखम् साह्यं कृतं ते सुमहत् विक्रान्तस्य हनुमतः क्रमतो योजनशतं निर्भयस्य भये सति रामशैष हि दूत्येन याति दाशरथेर्हरिः सत्क्रियां कुर्वतो तस्य तोषितोऽस्मि दृढं त्वया ततः प्रहर्षमगमद्विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं
स वै दत्तवरः शैलो बभूवावस्थितस्तदा हनूमांशमुहूर्तेन व्यतिचक्राम सागरम् ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशाम् सुरसाम् नागमातरम् अयम् वातात्मज श्रीमान् प्लवते सागरोपरि हनुमान् नाम तस्य त्वम् मुहूर्तम् विघ्नमाचर राक्षसम् रूपमास्ताय सुघोरम् पर्वतोपमम् दंष्ट्राकरालम् पिङ्गाक्षम् वक्त्रम् कृत्वा नभस्पृशम् बलमिच्छामहे ज्ञातुम् भूयश्चास्य पराक्रमम् त्वाम् विजेष्यत्युपायेन विषादम् वा गमिष्यति एवमुक्ता तु सा देवी देवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रति राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहम् प्लवमानं हनूमन्तम् आवृत्येदमुवाचः मम भक्ष्य प्रदिष्टस्त्वम् ईश्वरैर्वानरर्षभ अहं त्वाम् भक्षयिष्यामि प्रविषेदम् ममाननम् एवमुक्तसुरसया प्राञ्जलिर्वानरर्षभः प्रहृष्टवदन श्रीमान् इदम् वचनम् अब्रवीत् रामो दाशरथिर्नाम्ना प्रविष्टो दण्डकावनम् लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता सुता भार्या रावणेन यशस्विनी तस्या सकाशम् दूतोऽहम् गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साह्यम् विषयवासिनी अथवा मैथिलीम् दृष्ट्वा रामम् चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रम् सत्यम् प्रतिशृणोमि ते एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्माम् कश्चिदेशवरो मम तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यम् अब्रवीत् बलम् जिज्ञासमाना वै नागमाता हनूमतः प्रविश्य वदनं मेद्य गन्तव्यम् वानरोत्तम वर एष पुरा दत्तो मम धात्रेति सत्वरा व्यादाय वक्त्रम् विपुलम् स्थिता सा मारुते पुरः एवमुक्तसुरसया क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रम् येन माम् विषहिष्यसे इत्युक्त्वा सुरसाम् क्रुद्धो दशयोजनमायताम् दशयोजनविस्तारो बभूव हनुमान् तदा तं दृष्ट्वा मेघसङ्काशम् दशयोजनमायतम् चकार सुरसा चास्यम् 30 योजनमायतम् तद्दृष्ट्वा व्यादितं स्वास्यं वायुपुत्र सुबुद्धिमान् दीर्घजिह्वं सुरसया सुघोरं नरकोपमं स संक्षिप्यात्मनः कायं जीमूत इव मारुतः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः सो अभिपत्याशो तद्वक्त्रं निष्पत्य च महाजवः अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रम् दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तम् चन्द्रम् राहुमुखातिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यदा सुखम् समानयस्व वैदेहीम् राघवेन महात्मना तत्तृतीयम् हनुमतो दृष्ट्वा कर्म सुदुष्करम् साधु साध्विति भूतानि प्रशंसुस्तदा हरिम् स सागरमनादृश्यम् अप्येत वरुणालयम् जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पतगैश्च निषेविते चरिते कैशिकाचार्यैरैरावत निषेविते सिंहकुञ्जरशार्दूल पतगोरकवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते वज्राशनिसमाघातैः पावकैरुपशोभिते कृतपुण्यैर्महाभागैः स्वर्गजेद्भिरलङ्कृते
वहता हव्यमत्यर्थं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्क तारागणनिषेविते महर्षि गणगन्धर्व नागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्यपते शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरे विद्याधरगणैर्वरैः जगामवायुमार्गे तु गरुत्मानिव मारुतिः हनुमान् मेघजालानि प्राकर्षन् मारुतो यथा काला गरुसवर्णानि रक्तपीतसितानि च कपिना आकृष्यमाणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रावृषीन्दूरी वा भाति निष्पतन् प्रविशंस्तदा प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः भेजेऽम्बरं निरालम्बं लम्बपक्ष इवाद्रिराट् प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदं हि मे महत्सत्त्वं चिरस्य वशमागतम् इति संचिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गूकृतपराक्रमः प्रतिलोमेन वातेन महानोरिव सागरे तिर्यगूर्धमदश्चैव वीक्षमान ततः कविः प्रदर्शस महत्सत्त्वम् उत्थितं लवणाम्बसि तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननं कपिराजेन कथितं सत्त्वम् अद्भुतदर्शनम् छायाग्राहि महावीर्यं तदिदं नात्र संशयः स तां बुद्ध्वार्ततत्त्वेन सिंहिकां मतिमान् कपिः व्यवदत महाकायः प्रावृषीव बलाहकः तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास पातालाम्बरसन्निभं घनराजीव गर्जन्ति वानरं समिभद्रवत् तददश ततस्तस्य विवृतं सुमहन्मुखम् कायमात्रं च मेधावी मर्माणि च महाकविः तस्य विवृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानं निष्पावात महाबलः आसेतस्य निमज्जन्तं ददृशुः सिद्धचारणाः ग्रस्यमानं यथा चन्द्रं पूर्णं पर्वणि राहुना ततस्तस्य नखैस्तीक्ष्णैर्मर्माण्युत्कृत्य वानरः उत्पपाताथ वेगेन मनसम्पातविक्रमः तां तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य च कपिप्रवरो वेगाद्ववृदे पुनरात्मवान् हृतः कृत्सा हनुमता पपात लवणाम्बसि स्वयम्भुवैव हनुमां सृष्टस्तस्या निपातने तां हतां वानरेणाशु पतितां वीक्ष्य सिंहिकां भूतान्याकाशचारिणी तमूचुः प्लवगर्षभं भीममद्य कृतं कर्म महत्सत्त्वं त्वया हतं साधयार्थम् अभिप्रेतम् अरिष्टं प्लवतां वर यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं स्वकर्मसु न सीदति स तैः सम्पूजितः पूज्य प्रतिपन्न प्रयोजनः जगामाकाशमाविश्य पन्नकाशनवत्कपिः प्राप्तभूयिष्ठपारस्तु सर्वतः प्रतिलोकयन् योजनानां शतस्यान्ते वनराजिं ददर्श सः ददर्श च पतन्नेव विविधद्रुमभूषितं द्वीपं शाखां मृगश्रेष्ठो मलयोपवनानि च सागरं सागरानूपम् सागरानूपजान्द्रुमान् सागरस्य च पत्नीनां मुखान्यपि विलोकयन् स महामेघसङ्काशं समीक्ष्यात्मानम् आत्मवान् निरुन्धन्तम् इवाकाशं चकार मतिमान्मतिम्
कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः मयि कौतूहलं कुर्युरिति मेने महाकविः। ततः शरीरं संक्षिप्य तन्महीधरसन्निभं पुनः प्रकृतिमापेदे वीतमोह इवात्मवान्। तद्रूपमधिक संक्षिप्य हनुमान् प्रकृतौ स्थितः त्रीन् क्रमान् इव विक्रम्य बलिवीर्यहरो हरिः। स चारु नानाविध रूपधारी परं समासाद्य समुद्रतीरं परैरशक्य प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः। ततः स लम्बस्य गिरेः समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनालिकेरे महाद्रिक्रूटप्रतिमो महात्मा। ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिराजमूर्ध्नि कपिस्तु तस्मिन् निपपातपर्वते विदूय रूपं व्यथयन् मृगाद्विजान्। स सागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्य तीरे च महोदधेस्तदा ददर्श लङ्काम् अमरावतीमिव। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः।